यानेभ्यस्य ओं नमो नमः श्रवद्भ्यो अजाग्रद्भ्यस्य ओं नमो नमः शिष्टद्भ्यो अदावद्भ्यस्य ओं नमो नमः श्रभाभ्यः श्रभापतिभ्यश्च ओं नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च ओं नमः नमः व्याधिनीभ्यो विविज्यन्तेभ्यश्च ओं नमो नमः उगणाभ्यस्त्रगुंहतेभ्यश्च ओं नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च ओं नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च ओं नमो नमः गणेभ्यो गणपतिभ्यश्च ओं नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च ओं नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च ओं नमो नमः रथेभ्यो रथेभ्यश्च ओं नमो नमः रथेभ्यः रथपतिभ्यश्च ओं नमो नमः सेनाभ्यस्तेनानेभ्यश्च ओं नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च ओं नमो नमः स्वक्षद्विरतकारेभ्यश्च ओं नमो नमः कुलालेभ्यः खर्मारेभ्यश्च ओं नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च ओं नमो नमः षकृभ्यो तन्वकृभ्यश्च ओं नमो नमः मृगयेभ्यः स्वनेभ्यश्च ओं नमो नमः स्वभ्यस्तपतिभ्यश्च ओं नमः नमो भवाय च रुद्राय च नमः